अस्मिन् परिचर्चाक्रमे अहं सर्वप्रथमं प्रोफेसर् परमेश्वरनारायणशास्त्रीमहोदयं निवेदयामि, कृपया स्वस्य विचारान् अत्र प्रकटीकुर्वन्तु इति। हरि ओम्। सरस्वती श्रुतिमहती महीयताम्। अधिमञ्चं प्रतिष्ठिताः वक्तारः, अभिमञ्चं समुपस्थिताः श्रोतारः, पञ्चनिमेषाः इति मत्वा साक्षात् बिन्दुद्वयं विषयद्वयम् उपस्थापयितुम् इच्छामि। संस्कृतस्य विषये वेदाः भवन्तु, शास्त्राणि भवन्तु, काव्यानि भवन्तु, पुराणानि भवन्तु, किमपि भवतु, पाश्चात्याः भवन्तु अथवा भारतीयाः भवन्तु, तेषां ज्ञानं पूर्वं कथमासीत्, अधुना अद्यत्वे कथमस्ति। झटिति मया एका कथा स्मर्यते, कथां स्मरामि। गजान्धन्यायः। गजः अस्ति, सर्वे जानन्ति कथां। पञ्च षड् वा अन्धाः भवन्ति, द्रष्टुं साक्षात् चक्षुषा द्रष्टुं न शक्नुवन्ति अन्धाः। गजस्य समीपं, एलिफेण्ट् गजस्य समीपं गच्छन्ति। एकः अन्धः शुण्डां स्पृशति, द्रष्टुं न शक्नुवन्ति, स्पर्शज्ञानम्। अपरः शरीरं स्पृशति, अपरः पादं स्पृशति, एवं कर्णं स्पृशति। यदि कश्चन पृच्छति चेत् गजः नाम स्तम्भः, गजः नाम भित्तिः, गजः नाम शूर्पः, एवं वर्णयन्ति। तथा अहं केवलं पाश्चात्याः एवं कुर्वन्ति इति न वच्मि, भारतीयाः अपि एवं कुर्वन्तः सन्ति। कारणं सकारात्मकम् अथवा नकारात्मकम् उभयथा पूर्णज्ञानं नास्ति, अर्धज्ञानम्। अनेन संस्कृतविषये हानिः जायते। पूर्णतः जानन्तु, दूषणं करणीयं चेत् सम्पूर्णं ज्ञात्वा खण्डनं कुर्वन्तु। इयमेव परम्परा, भारतीया परम्परा इयमेव अस्ति। मण्डनं करणीयं चेत् पूर्णतः ज्ञात्वा कुर्वन्तु, सन्तोषाय भवति, तेन वर्धते। यदि अहम् एकवारं यदा सम्पूर्णतः पठितवान्, राजीव मल्होत्रा महोदयस्य बैटल फॉर संस्कृताय संघर्षः, वयं सर्वे संस्कृतेन जीवामः, विशेषतः संस्कृतज्ञाः वयम्, अन्येपि सन्ति संस्कृत अभिमानिनः। द्वितीयः बिन्दुः झटिति मम मनसि भर्तृहरेः एकं सुभाषितं मनसि आयाति। तत् किमस्ति? शिरश्शार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरं महीधराद् उत्तुङ्गात् अवनिम् अवनेश्चापि जलधिम् अधोधः अधः अधः गङ्गेयं पदमुपगता। अस्माकं स्थितिः भगीरथप्रयत्नः। भगीरथः स्वर्गलोकात् गङ्गाम् आनयति। इयं कथा ज्ञायते, प्रसिद्धा कथा, अतः कथां न वर्णयामि। भर्तृहरिः तस्य निरूपणं गङ्गायाः विषये करोति। एवं पवित्रगङ्गा, संस्कृतभाषापि गङ्गावत् पवित्रा। किन्तु का स्थितिः जाता? पूर्वं भगीरथः तपः कृत्वा कारणं भिन्नमस्ति। सगरपुत्राणां तस्य पितामहानां मोक्षाय सः कृतवान् इति कथा भिन्ना। सा स्वर्गलोके आसीत्। शिरः शार्वं स्वर्गात्, स्वर्गतः परमशिवस्य शिरसि आगता। शिरः शार्वं स्वर्गात् पशुपतिशिरसः क्षितिधरं। ततः पुनः प्रार्थना आसीत्, भूमिम् आगता, पुनः भूमेः पातालं गतवती। एवं अधः अधः तस्याः गमनं कारणं किं, प्रयोजनं किम् इति मा चिन्तयन्तु, केवलम् उदाहरणम् आंशिकं। कथं सा अधः अधः आगता। इयं स्थितिः संस्कृतस्य कृते जाता।
तत् कारणं किम् अत्र बैटल फॉर संस्कृत द बैटल फॉर संस्कृत संस्कृताय संघर्षः युद्धं तत्र बहु सुन्दररूपेण समग्र ग्रन्थे विषयकलनं कृत्वा निरूपितमस्ति किन्तु तस्य एकेन उदाहरणेन अहं निरूपयितुम् इच्छामि अन्ते भर्तृहरिः वदति तस्य कारणं किम् अस्माभिः संस्कृतज्ञैः भारतीयैः चिन्तनीयम् अधोधो गङ्गेयं पदमुपगता कारणं वदति विवेकभ्रष्टानां भवति विनिपातशतमुखः गङ्गायाम् आगते इति कथां कारणं प्रयोजनं त्यजन्तु गङ्गा अधः आगतवती अहं किमपि कर्तुं शक्नोमि इति अहङ्कारः आसीत् मम स्थानम् अत्युच्चैः अस्ति इति किन्तु कारणान्तरात् विवेकः यदा भ्रष्टः तदानीम् अधः अधः स्थितिम् उपगता इति सः उदाहरणं ददाति अतः पूर्वं यथा आसीत् संस्कृतगङ्गायाः स्थानं तादृशं स्थानं प्राप्तुं पुनः अस्माभिः प्रयत्नः करणीयः खण्डनं भवतु विमर्शः भवतु सम्पूर्णतः ज्ञात्वा यः करोति तदङ्गीकुर्वन्तु यः कश्चन लिखति यः कश्चन तादृशं पाश्चात्य विद्वान् अथवा भारतीयः तादृशः विद्वान् लिखति इति अन्धवत् अङ्गीकरणं मास्तु विचिन्त्य परित्यागो वा अङ्गीकारो वा भवतु इत्येव मम विचारः एतदर्थम् अवसरं दत्तवद्भ्यः कार्तज्ञं निरूप्य विरमामि धन्यवादः